समायुक्तं नागवल्लेतलेरुदं कर्पूरचूर संयुक्तं तांबूलं प्रतिगृह्यतां नालीकेर कंठध्वज कदलीफल शाक अन्न भक्ष्यवर्गाणि फल समूहानि रक्तवर्ण बृहत् कदलीफल काश्मीर फल नारंगफल दाडिनी फल पुष्टिफल वर्गाणि फल फल समूहानि स्वाहा निवेद्य अमृतोपकारं निवेदयामि। ओम योपां पुष्पं वेद पुष्पवान् प्रजावान् पुष्पवान् भवति चंद्रमा पापां पुष्पं पुष्पवान् प्रजावान् पुष्पवान् भवति ययेवं वेद योपामायुतनं वेद आयुतनवान् भवति संवत्सरो वा अपामायुतनम् आयुतनवान् भवति यः संवत्सरस्यायुतनं वेद आयुतनवान् भवति आपो वै संवत्सरस्यायुतनम् आयुधनवान् भवति य एवं वेद।